शिवाय, ओम नमः शिवाय, ओम नमः शिवाय, ओम नमः शिवाय। जटाटवी गलज्जलत् प्रवाह प्लावितस्थले गले बलं व्यलम्बितं भुजङ्गतुङ्गमालिकं डमड् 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 निनोदवः डमरवयं चकार चण्डताण्डवं तुनो तुनो शिव शिवम्। जटाकटः सम्भ्रमं भ्रमन्निलिम्पनिच्छरि विलोलवीचिवल्लरी विराजमानमूर्धनि धगत् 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 जल ललाटपट्टपावके किशोरचन्द्रशेखर रतिप्रतिक्षणं मम। धराधरेन्द्रनन्दिनी विलास बन्धुबन्धुरे सुरदिगन्त संसति प्रमोदमान मानसे कृपाकटाक्ष घोरणी निरुद्ध दुर्धरापदि क्वचिद्दिगम्बरे मनो विनोदमेति वस्तुनि। जटाभुजंग पिंगल स्पृहत्फणामणि प्रभा कदम्ब कुंकुमद्रव प्रलिप्त दिग्वधुमुखे मदान्ध सिन्धुरे स्फुरत् भगुत्तरीय मे दूरे मनोविनोद मदाद्भुत निभर्तु भूतभर्तरि। सहस्रलोचन प्रभुत्व शेषलख शेखरे प्रसुन्धुळी धोरणी विदुसाराहि पीठबु भुजंग राजमालया निबध जाट जुटक श्रिय चिराय जायतं चकोर बन्धुशेखर। ललाट चत्वरे ज्वल धनंजय स्फुलिंगभा निपीत पंचसायके नमो निर्लिम्पनायके सुधामयूखलेखया विराजमान शेखरे महाकपाली संपद शिरोजटालमस्तुन। कराल भाल पट्टिका धगत धगत धगज्ज्वल धनंजया हृदि कृतं प्रचंड पंचसायकं धराधरेन्द्र नंदिनी कुचाग्र चित्रपत्रके प्रकल्पनैक शिल्पिनी त्रिलोचने रतिर्मम। नवीन मेघमंडली निरुद्ध दुद्धरा स्फुरत् कुहु निषिद्धनितम प्रबन्धवदकं धरं निर्लिङ्पनी झरिधरस्तनोतिकृति सिन्धुर कलानिधान बन्धुर श्रियं जगत धुरन्धर। प्रफुल्ल नील पंकज प्रपंच कालिम प्रभा बलं विकण्टकं दली रुचि प्रबद्धकं धरं स्मरच्छिदं पुरच्छिदं भवच्छिदं मखच्छिदं गजच्छिदान्धकच्छिदं तमं च कच्छिदं भजे। अखर्व सर्वमंगला कला कदम्ब मंजरी रसप्रवाह माधुरी विजृंभणा मधुव्रतं स्मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकं धकान्तकं तमं तकमं तकं भजे। जयत्तद भवि भ्रमि भ्रमि भुजंगमसस्वति निक्रमक्रमस्पर कराल भाल हव्यवाट धीमि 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 ध्वन मृदंग तुंग मंगल ध्वनिक्रम प्रवर्तित प्रचंड तांडव शिव। द्रासौदि चित्र तलपय भुजंग मुक्त कस्रवर गरिष्ठ रत्नलोष्टया सहृदि पक्ष पक्षयो तुषार बिंद चाक्षुष प्रजामही महेन्द्रयो समप्रवर्तित कदा सदा सुखी भवाम्यहम्। प्रचंड बाणवानल प्रभासुव प्रचारणी महाष्ट सिद्धिकामिनी जना बहुत जल्पना विमुक्त वामलोचना विवाह कालिकध्वनि शिवेति मंत्रभूषणा जगज्जायं जायतम्। कदा निर्लिम्पनिच्छरी निकुंज कोटरे वसन विमुक्त दुर्मति सदा स्थिर समन कलावहन विलोल लोलोचन ललाम भाल लग्नक शिवेति मंत्रमूर्जरन सदा सुखी भवाम्यहम्। नमामि पार्वतीपति नमामि जाह्नवीपति नमामि भक्तवत्सल नमामि फाललोचन नमामि चंद्रशेखर नमामि दुःखमोचन तदीय पादपङ्कजं स्मराम्यहं नटेश्वरम्। इदं हि नित्यमेव मुक्तमूलमरमंस्तव पठन स्मरण द्रगुण नरविशुद्धिमेति सन्तुतं हर गुरौ सुभक्तिमा कायति नान्यथा गति विमोहनं हि देहिनं सुशंकरास्य चिन्तनम्। पूजा वसन समय दशमन्त्र शीतं ज शंभु पूजन परं पंची प्रदोष तस्यं स्तरांगरथ गजेन्द्र तुरंग मुक्तं लक्ष्मी सदैव सुमुखीं प्रददाति शंभु। इति श्री राधाताकृत्यं शिवतांडव स्तोत्र संपूर्ण।